सर्वेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः पतये हर हर महादेव मापोहिष्ठामयो भुवस्थान ऊर्जे दधातना महेरणाय चक्षसे वश्यस्य भाजयते हनः उशतीरिव मातरः तस्मा अरङ्गमामवायस्य खजाय जन्वधा आपो जनयधाचनः श्रीनन्दीश्वरस्वामिने नमः शुद्धोदकस्नानं समर्पयामि ॐ शुक्रमर्जोतेजसि देवो महेरणाय चक्षसे यो वः शिवतमोरसस्तस्य भाजयते हनः उशतीरिव मातरः तस्मा अरङ्गमामवायस्य खजाय जन्वधा आपो जनयधाचनः श्रीनन्दीश्वरस्वामिने नमः इति शुद्धोदकस्नानौ समर्पयामि अथ मधुस्नानाञ्च करिष्ये ॐ मधुवातार्तायते मधुक्षरौ ते सिन्धवः माध्वेर्न घोरघोरतरेभ्यः स्नानं समर्पयामि ॐ स्वादुः भवस्व दिव्याय जन्मने स्वादुरिन्द्राय सुहवे ఇప్పుడు దీనికి క్యాప్ వేయొచ్చు మళ్ళీ బాగా లోపలికి అరగొట్టాలి ఆ పనుని అరగొట్టి బోల్డ్ తతంగం అసలు ఇవాళ అయిపోయేటట్టు చేస్తాయి 11:30కి వెళ్ళాలి 11:30కి రమ్మని టైం వేసింది దాంట్లో నేను 10:30 అట్లా వెళ్తా देवाग धीमहि तन्नो रुद्रः प्रचोदयात् ॐ श्रीनन्दिकेश्वरस्वामिने नमः इति मधुस्नानौ समर्पयामि घोरेभ्यो घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः नमस्करोमि नमः पार्वतीपतये हर हर महादेव हर ओ हस्ते बिभर्ष्यस्थवे शिवाङ्गिरित्रताङ्गुरुमाहि गुंसे पुरुषं जगतो वजसा त्वा गिरिशाच्छा वदामि यथा नः सर्वमिज्जगत यक्ष्मगो सुमना असतो जदति भक्ताः प्रथमो दैव्याभिषको अभिगुश्च सर्वाञ्जं भयन् सर्वा यातु धान्यः स्थाम्र अरुणभुतभद्रः समङ्गलः क्षेमागो रुद्रा अभितो दिक्षु श्रिता सहस्रशो वैशाखो हेळ ईमहि वसर्मदनीलग्रे वाविलोहितः तैनं गोपा अदृशन्नदृशन्नुदहार्यः विश्वभूतानि सदृष्टो मृडजातिनः अस्तो नीलग्रीवाय सहस्राख्याय मेडुजे अथो ये अस्य सत्त्वानो हं तेभ्यो करन्नमः
याश्च ते हस्त इजवः पराता भगवो वपा वपत्यधनस्त्वगो सहस्राक्षस्य ते शुधे शिवो नः सुमना भवा धनगवर्धिना विशल्या बाणभागो वदा अनेशन्नस्येषव आभुरस्य निषङ्गतिः हेतिर्मेढुष्णमहस्ते बभूवते धनः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजास्ते अस्त्वायुधाय नातताय दृष्णवे उभाभ्यामुत ते नमो बाहुभ्यां तव धन्वने धन्वनो हेतिरस्मान् वृणक्त विश्वतः अथोय इषुधिस्तवारे अस्मन्निधेहितौ नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्रयम्बकाय त्रिपुरान्तकाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यबाहवे सेनान्ये दिशान्धपतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः तस्मिञ्जराय त्विधीमते पथीनां पतये नमो नमो बभ्लुषाय व्याधिने नानां पदये नमो नमो हरिकेशायोपवीतिने उष्ठानां पदये नमो नमो भवस्य हेत्यै जगतां पदये नमो नमो रुद्राय तथाविने क्षेत्राणां पदये नमो नमः सूताय यवनानां पदये नमो नमो रोहिताय स्तपतये वृक्षाणां पदये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भुवन्तये वायुस्कृताय औषधीनां पदये नमो नमः उच्छेर्घोषाय क्रन्दयते पथीनां पतये नमो नमः कृष्णवेदाय धावते सत्त्वनां पतये नमो नमः सहमानाय निर्व्याधिन आव्याधिनीनां पतये नमो नमः गगभाय निषङ्गिणे स्थे धावद्भ्यश्च वो नमो नमः सभाभ्यः सभाभ्यः सभापतिभ्यश्च वो नमो नमः अश्वेभ्यश्वपतिभ्यश्च वो नमः नमः व्याधिनीभ्यो विविद्यन्तेभ्यश्च वो नमो नमः गणाभ्यस्त्रिगोहतीभ्यश्च वो नमो नमः गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्रतुभ्यः सङ्ग्रहेतृभ्यश्च वो नमो नमः दक्षभ्यो रथकारे वो नमो नमः कुलालेभ्यः कर्मालेभ्यश्च वो नमो नमः पुञ्जिष्ठेभ्यो निषादेभ्यश्च वो नमो नमः ईशकृद्भ्यो दन्वकृद्भ्यश्च वो नमो नमो मृगयुभ्यश्वनिभ्यश्च वो नमो नमः स्वभ्यश्वपतिभ्यश्च वो नमः नमो भवागज रुद्रागज नमः शर्वागज पशुपतये च नमो नीलग्रीवाय गण्डाय जनमत्तपर्तिने सव्युक्तदेवाय जनमः सहस्रधन्वने जनमो गिरिशाय जजिपिविष्टाय जनमो
मीढुष्टमाय जेजुमथे च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षि च नमो वृद्धाय च संवृध्वने च नमो अग्र्याय च प्रथमाय नमः आसवे च जिराय च नमः शीघ्रियाय च शेभ्याय च नमः ऊर्म्याय च वस्वन्याय च नमः स्रोतस्याय च दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगल्भाय च नमो जगन्याय च पुत्र्याय च नमः सोऽभ्याय च प्रतिधर्याय च नमो जाम्याय च क्षेम्याय च नमः वर्याय च कल्याय च नमः आशुषेणाय चाशुरथाय च नमः शूराय च वभिन्दते च नमो वर्मिणे च वरोधिने च नमो भिल्मिने च कवदिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो कृष्णवे च प्रमृषाय च नमो धूलाय च प्रहिताय च नमो निषङ्गिने च सुधिमते च नमस्तीक्ष्णे च वेजायुधने च नमः स्वायुधाय धन्वने च नमः श्रुत्याय च पत्याय च नमः काट्याय च नीप्याय च नमः सूद्याय च सरस्याय च नमो नाट्याय च वैकुण्ठाय च नमः कूर्याय च अप्याय च नमो वात्याय च हर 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 नमः सोमाय च रुद्राय च नमः स्थाम्राय अरुणाय च नमः शृङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्द्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेभ्यो नमः स्थाराय नमः शम्भवे च मयो भवे च नमः शङ्क राय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्ध्याय च गौर्याय च नमः भार्याय च वार्याय च नमः प्रदरणाय च उत्करणाय च नमः आधार्याय च आद्याय च नमः शिष्याय च फेन्याय च नमः गत्याय च प्रवाह्याय च नमः हिरण्याय च प्रपत्याय च नमः क्षयोशिलाय च क्षयनाय च नमः कवर्धिने च पुलस्थये च नमो गोष्ठ्याय च गृह्याय च नमस्तल्प्याय च गेह्याय च नमः खाट्याय च गक्वरेष्ठाय च नमो हृदयाय च निवेश्याय च नमः फागो सव्याय च रजस्याय च नमः शुष्याय च हरित्याय च नमो लोप्याय च लप्याय च नमः ऊर्व्याय च सौर्म्याय च नमः फर्ण्याय च वर्णछद्याय च नमो पगुरमानाय च विघ्नते च नम आख्यदते च प्रख्यदते च नमो वह्किरकेभ्यो देवानागो हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विजन्वत्केभ्यो नम आनिर्हतेभ्यो नम आमीवत्केभ्यः येषां पुरुषाणामेषां पशूनां माभेरमारोमो येषां किञ्चन ममतो शिवा रुद्रस्य भेषजेदयानो मृडैव से इमागो रुद्राय तमसे कवर्धिने जयद्वीराय प्रभरामहे यदा नश्यमसद्विपदे चतुष्पदे विश्वपुष्ठं ग्रामे अस्मिन् अनातुरौ नो
रुद्रोतनोमयस्कृति क्षयद्वीराय नमसा विधीमति यच्छञ्जयोष्टमनुरागज पिता ददस्यामतवरुद्र प्रणीतो मानो महान्तमुतमानो मोदमातरं प्रियामानस्तनुवो रुद्ररीरिजः मानस्थकेतनये मानायुजमानो घोषमानो अश्वेश्वरीरिजः वीरानमानो रुद्रभामितो वधीर्हविष्मन्तो नमसा विधेमते आरात्ते गोग्नबुधपौरुषग्ने खगद्वीराय सोम्नमस्मे ते अस्तु रक्षा च नो अधिज देव ब्रूह्यथा च नः शर्म यच्च द्विवर्हाः श्रुतं कर्तसदौ युवानो मृगन्न भीममुपहर्त्ममुग्रौ दृढाचरित्रे रुद्रस्तवारो अन्यन्ते अस्मन्निव बन्धुसेनाः रुद्रस्य हेतिर्वृणक्तवरित्वेषस्य दुर्मतिरघाय स्थिरा मगवद्भ्यस्तनुष्वमीड्वस्तोकाय तनयाय मृडयाष्टमशिवतमशिव नः सुमना भव परमे वृक्ष आयुधौ निधाय कृत्तिं वसान तव हेतयः तासामीशानो भगवः पराचीनामुकाकृति सहस्राणि सहस्रशो ये रुद्रा अतिभूम्या सहस्रयोजने वसन्वानि तन्मसि महत्यर्णवेऽन्तरिक्षे भवा अधीग्रीवाशितिगण्ढा शर्वा अतः क्षमाचरा ग्रीवाश्रितिगण्ठादिवगो रुद्रावपश्रिता वृक्षेषु तस्मिञ्जरा नीलग्रीवा विलोहिता भूतानामधिपतयो विशकासाखपर्धिनः अन्येषु विविध्यन्ति पात्रेषु पिबतो जनानो पतिरक्षय ऐलवृधाय व्युदः तीर्थानि प्रचरन्ति सृगावन्दो निषङ्गिनः एतावन्तश्च भोजागोसश्च दिशा रुद्राविदस्थिरे तेषागो सहस्रयोजने वसन्वानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्या येऽन्तरिक्षे ये दिवि येषामन्नं वातो वर्षमिषमस्थेभ्यो दश प्राचेर्दश दक्षिणा दश प्रतीचेर्दशोऽधीचेर्दशोर्ध्वास्थेभ्यो नमस्ते न मृडयन्तो तेजोद्विष्मो यश्च द्वेष्ठितं जम्भे दधामि भगौ यजामहे सुगन्ध्यो पुष्टिवर्धनो उर्वारुकमिव बन्धनात् मृत्योर्मुक्षि यमामृतात् रुद्र अग्नव्य अप्सुयवषधेशय रुद्र विश्वा भवना विवेश तस्मै रुद्राय नमो अस्तु नमोष्ठहेयस्य शुश्रधन्वाय विश्वक्ष्य क्षयति भेषजस्य यक्ष्वा महेशो मनसाय रुद्रं नमोभिर्देवमशरन्दवस्य अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभेषजोऽयं शिवाभिवर्षणः एते सहस्रमयुतो माया प्रत्यो मर्याहन्तवे तान् यज्ञस्य मायया सर्वानवययामहे मृत्यवे स्वाहा मृत्यवे स्वाहा प्राणानां ग्रन्थिरजरुद्रादिशान्तकः तेनान्नेनाप्याय
ध्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि सदा शिवमेकाच मे तिस्रश्च मे पञ्चच मे सप्तच मे नवच मे एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च मजेकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मजेकत्रिंशच्च मे त्रयस्त्रिंशच्च मे तच्च मे चतुस्रश्च मे स्तौच मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशच्च मे चत्रिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे अष्टाचत्वारिंशच्च मे वाजश्च प्रसवश्च द्विजश्च क्रतुश्च शुभश्च मूर्धाजव्यस्नियस्यां ध्यायनश्चान्द्यश्च भौवनश्च भुवनश्चाधिपतिश्च इडादेवहोर्मनोर्यज्ञनिर्बृहस्पतिरुग्धामदानि जगोषिषद्विश्वे देवासोक्तवाचः पृथिवीमातरमामाहि गौषेर्मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुमदिष्यामि मधुमते देवेभ्यो वाचमुद्याजगोजुश्रूषेण्यां मनुष्ये भ्यस्तम्मा देवा अवन्तु शोभायै पितरो नुमदन्तु ॐ शान्ति शान्ति शान्तिः सहना भवतु सहनो भुनक्तु वीर्यं करवावहै तेजस्विनामधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः श्रीनन्दीश्वरस्वामिने नमः కరెక్టేలే ఇది కూడా కావాలిగా రావుని చెప్తున్నారా అలాగే ఫ్రెండ్గా ఫ్రెండ్ కది నా కళ్ళు కనపడు అదే ఎత్తేను ఈశ్వరస్వామినే నమః భస్మవిలేపనం సమర్పయామి లైటింగ్ ఏది బాగా కనపడుతుందని ఇది బాగా తీసుకుంటాను అది బాగా తీసుకుంటాను ఇదే బాగా తీసుకుంటాను లైటింగ్ శ్రీనందీశ్వరస్వామినే నమః శ్రీగంధాం ధారయామి ఆజనేతే పరాగణే దుర్మారోహంత పుష్పిణీ పదాశ్చ పుండరీకాని సముద్రస్య గృహాణి శ్రీనందీశ్వరస్వామినే కుంకుమ విలేపనం సమర్పయామి తీక్ష్ణశృంగాయ విద్మహే వేదపాదాయ ధీమహి తన్నో వృషభః ప్రచోదయాతు సిగ్నల్ లేదురా తన్నో నందిః ప్రచోదయాతు నమః ఓం బ్రహ్మరూపిణే నమః ఓం శివధ్యానపారాయణాయ నమః ఓం వేదపాదాయ నమః ఓం విరూపాయ నమః ఓం వృషభాయ నమః ఓం తుంగశైలాయ నమః ఓం శివప్రియాయ నమః ఓం దేవదేవాయ నమః ఓం విరాజమానాయ నమః ఓం నటనాయ నమః ఓం అగ్నిరూపాయ నమః ఓం ధనప్రియాయ నమః ఓం శీతచామరధారిణే నమః ఓం వేదవేదాంగాయ నమః ఓం
कनकप्रियाय नमः ओम कैलासवासिने नमः ओम देवाय नमः ओम स्थितपादाय नमः ओम स्मृतिप्रियाय नमः ओम श्वेतोपवीतने नमः ओम नाट्यनन्दकाय नमः ओम किङ्किणीधराय नमः ओम अब्दशम्भोगिने नमः ओम हटकेशाय नमः ओम हेमभूषणाय नमः ओम विष्णुरूपिणे नमः ओम पृथ्वीरूपिणे नमः ओम निधीशाय नमः ओम शिववाहनाय नमः ओम बलिप्रियाय नमः ओम चारुहासाय नमः ओम शम्भुगिने नमः ओम वेदसाराय नमः ओम नवतृणप्रियाय नमः ओम मन्त्रसाराय नमः ओम प्रत्यक्षाय नमः ओम शीघ्राय नमः ओम ललामालिकाय नमः ओम शिवयोगिने नमः ओम जलाधिपाय नमः ओम चारुरूपाय नमः ओम वृषेशाय नमः ओम सोमसूर्याग्निलोचनाय नमः ओम सुंदराय नमः ओम सोमभूषणाय नमः ओम सुवक्त्राय नमः ओम कलिनाशनाय नमः ओम सुप्रकाशाय नमः ओम महावीर्याय नमः ओम हंसाय नमः ओम अग्निमयाय नमः ओम प्रभवे नमः ओम वरदाय नमः ओम रुद्ररूपाय नमः ओम मधुराय नमः ओम कालिकप्रियाय नमः ओम विशिष्टाय नमः ओम दिव्यरूपाय नमः ओम उज्ज्वलिने नमः ओम ज्वालानेत्राय नमः ओम संवर्ताय नमः ओम कालाय नमः ओम केशवाय नमः ओम सर्वदेवताय नमः ओम श्वेतवर्णाय नमः ओम शिवासिनाय नमः ओम चिन्मयाय नमः ओम शम्भुगपट्टाय नमः ओम श्वेतचामरभूषणाय नमः ओम देवराजाय नमः ओम प्रभानन्दिने नमः ओम पंडिताय नमः ओम परमेश्वराय नमः ओम विरूपाय नमः ओम निराकाराय नमः ओम चिन्मदैत्याय नमः ओम नासासूत्रे नमः ओम अनन्तेशाय नमः ओम वारानन्दिने नमः ओम सरसाय नमः ओम विमलाय नमः ओम पट्टसूत्राय नमः ओम कालकण्ठाय नमः ओम शैलाधिने नमः ओम शिलाधनाय नमः ओम कारणाय नमः ओम श्रुतिभक्ताय नमः ओम वीरघण्टाधराय नमः ओम धन्याय नमः ओम विष्णुनन्दिने नमः ओम शिवज्वालाग्रहिणे नमः ओम भद्राय नमः ओम अनघाय नमः ओम वीराय नमः ओम ध्रुवाय नमः ओम धात्रे नमः ओम श्वेताय नमः ओम प्रदोषप्रियरूपिणे नमः ओम वृषाय नमः ओम कुण्डलद्रुते नमः ओम भीमाय नमः ओम शीतवर्णस्वरूपाय नमः ओम सर्वात्मने नमः ओम सर्वविख्याताय नमः ओम परिमलपत्र पुष्पाक्षत पूजां समर्पयामि तीक्ष्णशृङ्गाय विद्महे वेदपादाय धीमहि तन्नो वृषभः प्रचोदयात् श्रीनन्दिकेश्वर स्वामिने नमः पुष्पमालिकां समर्पयामि श्रीनन्दिकेश्वर स्वामिने नमः पुष्पं समर्पयामि श्रीनन्दिकेश्वर स्वामिने नमः इति पुष्पोपचार पूजां समर्पयामि
నమస్కారం